पश्यन्तु मित्राणि, अत्र मया निर्मितम् अस्ति मात्राज्ञानचक्रं। संस्कृतविषयस्य महत्त्वपूर्णं TLM अर्थात् शिक्षण अधिगम सामग्री इति भविष्यति। अनेन माध्यमेन वयं सरलतया रोचकतया च मात्राज्ञानं पाठयितुं शक्नुमः। अत्र पश्यन्तु आकारस्य मात्रा, अत्र ह्रस्व इकारस्य कि, अत्र दीर्घ इकारस्य मात्रा अस्ति की, अत्र ह्रस्व उकारस्य कु, अत्र दीर्घ उकारस्य कु, ऋकारस्य मात्रा क्रि, अत्र एकारस्य मात्रा अस्ति के, कै, को, कौ। अनेन माध्यमेन वयं रोचकतया सरलतया च मात्राज्ञानविषये पाठयितुं शक्नुमः।